सूत्रं किमस्ति अजाविभ्यां ध्यन् इति सूत्रमस्ति अग्रिमं सूत्रं तद् अजाविभ्यां ध्यन् इति तत्र वयं तस्य विवरणं पश्यामः अजाविभ्यां ध्यन् इति द्विपदं सूत्रं प्रत्ययः नवीनः प्रत्ययः ध्यन् इति प्रत्ययः ध्यन् इति प्रत्ययः अवादिभ्यां ध्यन् इति ध्यन् प्रत्ययः तस्मै हितम् इति अत्र अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकाद इत्यादि यथा पूर्वं तत्र भवति तत्र किमस्ति चतुर्थी समर्थान्त पदद्वयम् अज अनन्तरम् अवि समानार्थकशब्दाः भवन्ति अज इति अज अवि इति भेड इति वदति खलु तत्रापि एक अच प्रकारः अज अवि अज अवि इति अजशब्दः अविशब्दः एतेभ्यः अजेभ्यः अथवा अजाभ्यां युवा हितम् इत्यर्थः अथवा अविभ्यः हितम् इत्यर्थः एवं तत्र एवं शब्दद्वयम् एतेभ्यः हितम् इत्यर्थे किं भवति तत्र थ्यन् इति प्रत्ययः भवति थ्यन् इति प्रत्ययः अजश्च अविश्चेति द्वन्द्वः इति अजावि इति अविशब्दस्य कित्वेपि अजाद्यदन्तमिति इति अजन्तस्य पूर्वनिपातः अस्तु सर्वं समासविषयः किम् उदाहरणं अविथ्यायुधिः इति अस्ति अजथ्यायुधिः इति अस्ति अजथ्या इति तत्र अजथ्या इत्यस्य कः अर्थः भवति तत्र अजेभ्यः हिताः इत्यर्थे तद् किमस्ति तत्र अजथ्या इत्युक्ते तस्य न जानामि यूधिः इति शब्दः अस्ति यूधिः इत्युक्ते यूधिः इति कस्मिन् अर्थे प्रयुज्यते शब्दः श्रुतपूर्वः अज विषये कथं भवति अमरकोशे किम् उक्तमस्ति यूधि इति शब्दः भवति यूधि गणः अस्ति यूथः एकनिमेषः इदानीं वदामि यूथिका इति दृश्यते अत्र यूथि यूथिका यन्त्रोपादित पुष्पविशेषः स्थानमिति यूथि इति अहं न जानामि किमपि चारा स्यात् तस्य कृते खादितुं वा यूथि ए काइंड ऑफ जास्मिन फॉर इट्स फ्लावर यूथि इत्यस्य वस्तुतः पुष्पपर्यायः वदति तत्र पुष्पपर्यायः दर्शयति यूथ इति एक अस्तु किमपि स्यात् चारा स्यात् तस्य कृते खादितुं योग्यं किमपि स्यात् तस्मिन् अर्थे स्यात् इति अहं पश्यामि तत्र तथा यूथि इति शब्दः एवं तस्मिन् अर्थे एव दृश्यते अत्र काइंड ऑफ फ्लावर इति दृश्यते अमरकोशे सर्वत्र तेन कारणेन अहं तदेव स्यात् तस्य कृते खाद्यं योग्यं किमपि स्यात् कस्य कृते अजानां कृते तर्हि तत्र इदानीं वयम् अग्रे गच्छामः तत्र अजथ्या इति शब्दः अजथ्यायूधिः इति शब्दः तत्र अजथ्यायूधिः इति अजशब्दात् किं भवति अजशब्दात्
तत्र अनेन अजाभ्यः हितम् अथवा अजेभ्यः हितम् इत्यर्थे तत्र हिताः इत्यर्थे अजशब्दात् ध्यन् इति ध्यन् प्रत्ययः अजथ्य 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 इति शब्दः थ्यन् प्रत्यये नकारः इति भवति अजथ्य अजथ्य इति रूपं भवति तत्र टापु प्रत्ययः भवति अजथ्या इति स्त्रीलिङ्गे रूपं भवति अजथ्या टापु प्रत्ययान्तः शब्दः एवमेवम् अविथ्या अवि इति शब्दात् थ्यन् प्रत्यये अविथ्या इति समानार्थः अज अवि इति किं भवति अजानाम् अजविशेषः यदा अज इति सामान्य अजः अनन्तरम् अवि इत्युक्ते यस्य रोमार्थं यस्य उपयोगः भवति रोमनिर्माणाय तद् अवि इत्युच्यते तत् सर्वे अजविशेषाः अजविशेषाः आत्मन् विश्वजन भोगोत्तर पदात् खः इति अग्रिमं सूत्रम् आत्मन् विश्वजन भोगोत्तर पदात् खः इति अग्रिमं सूत्रम् आत्मन् विश्वजन भोगोत्तर पदात् ख प्रत्यय विधायकं सूत्रम् तस्मै हितम् इत्येव अर्थः तस्मै हितम् इत्येव विषयम् अनुसरति तद्धिताः या प्रातिपदिकात् प्रत्ययः परश्च इति तत्र आत्मन् के शब्दाः आत्मन् विश्वजन् भोगोत्तरपद अर्थात् भोगशब्दः उत्तरपदरूपेण भवति येभ्यः हितम् इत्यर्थे किं भवति खप् प्रत्ययः स्यात् इत्यर्थः के शब्दाः पुनरेकवारम् आत्मन् विश्वजन भोगोत्तरपद भोगशब्दः उत्तरपदं भवति भोगोत्तरपद इति वदति भोगोत्तरपदः इत्युक्ते तत्र एवं वक्तव्यं भवति यदा यदा भोगोत्तरपदमिति तत्र भवति राजभोगः पितृभोगः इत्यादि शब्द मातृभोगः इत्यादि भोगोत्तरपदशब्दाः भवन्ति तेभ्यः तत्र किं भवति तत्र एतेभ्यः खप् प्रत्ययः भवति इति तत्र एकं सूत्रं तदनन्तरं तेन सह एव अपरमपि सूत्रमस्ति तद् मिलित्वा भवति तदनन्तरं पुनः कारण प्रसङ्गवशात् रूप सिद्धिनिमित्तम् इतोपि एकं सूत्रम् आवश्यकं भवति प्रक्रियानिमित्तं तद् वस्तुतः षष्ठाध्यायस्य सूत्रमस्ति पञ्चमाध्यायस्य नास्ति तदपि उक्त्वा वयम् अग्रे तदनन्तरम् उदाहरणानि भवन्ति आत्माध्वानौ घे इति आत्मा अध्वानौ इति शब्दद्वयम् आत्मा अध्वानौ इति शब्दद्वयम् इति तत्र किं भवति आत्माध्वानौ इति तत्र प्रकृत्या इति भस्य इति अङ्गस्य इति अधिकारः भवति तत्र खप् प्रत्यये परे एतयोः द्वयोः शब्दयोः प्रकृतिभावः भवति टिलोपः न भवति इत्यर्थः टिलोपः न भवति इत्यर्थः आत्मन् इति शब्दः अध्वन् इति शब्दः के शब्दाः आत्मन् अनन्तरम् अध्वन् एतयोः द्वयोः शब्दयोः किं भवति तस्य खे परे खप् प्रत्यये परे एतौ खे प्रकृत्या स्तः अर्थात् तत्र नस्तद्धिते इति टिलोपः न भवति तत्र किं भवति खप् प्रत्यये परे प्रकृतिभावः भवति इत्यर्थः प्रकृतिभावः भवति इत्यर्थः आत्मने हितं पश्यतु आत्मने हितम् इत्यर्थे आत्मनीनम् इति उदाहरणम् आत्मने हितम् आत्मने हितम् इत्यर्थे आत्मनीनम् आत्मने हितम् आत्मन् शब्दः खप् प्रत्ययः खप् प्रत्ययस्य ईन आदेशः आयनेयीनीयः इति सूत्रेण तर्हि आत्मने ईन प्रकृतिभावः भवितुम् अर्हति
परन्तु प्रकृतिभावस्य इदानीं तत्र अपवादरूपेण किं भवति प्रकृति टिलोपः भवितुम् अर्हति तस्य स्थाने इदानीं प्रकृतिभावः कृतः तर्हि लोपः न भवति आत्मन आत्मनयीन आत्मनीन सुप्रत्यये आत्मनादेशे पूर्वे आत्मनीनम् विश्वजनीनम् इति तत्र द्वितीयः शब्दः अस्ति विश्वजनशब्दः विश्वजनीनम् इति उदाहरणम् विश्वजनीनम् इत्युक्ते सर्वजनेभ्यः विश्वस्मै जनाय हितम् इति सर्वलोकाय हितम् इत्यर्थः विश्वस्मै जनाय हितम् इति विश्वजन शब्दात् ख प्रत्यये सति ईन आदेशे विश्वजनीनम् इति ईन आदेशे विश्वजनीनम् इति रूपं भवति तत्र कर्मधारयादेव इष्यते इति उक्तं तत्र कर्मधारयादेव इष्यते इति अयं विषयः विश्वजन शब्दः ख प्रत्ययः कर्मधारय समासे एव भवति तेन कारणेन तत्र तत्पुरुष समासे तु न भवति कर्मधारय समासे एव भवति इति षष्ठी तत्पुरुषात् बहुव्रीहेः च अयं ख प्रत्ययः न भवति छ प्रत्ययः भवति इत्यर्थः षष्ठी तत्पुरुषात् अनन्तरं बहुव्रीहेः च किं भवति छ प्रत्ययः भवति यदा विश्वः यदा विश्वस्य जनः विश्वजनः तस्मै हितं यदि विग्रहं करोति तर्हि तत्र तु किं न भवति तत्र तु विश्वजनीन ख प्रत्ययः न भवति छ प्रत्ययः भवति विश्वजनीयम् इति रूपं भवति विश्वस्य जनः विश्वजनः यदि षष्ठी तत्पुरुषः पुनः विश्वः जनः यस्य इति बहुव्रीहि विश्वः जनः यस्य इति बहुव्रीहि समासः भवति विश्वजनः तस्मै हितम् इति वदति चेदपि तत्रापि छ प्रत्ययः एव भवति विश्वजनीयम् इति भवति एतदेक विशिष्टः नियमः तत्र कर्मधारयादेव इष्यते इति भाष्यवचनमस्ति एतत् भाष्यवचनमस्ति कर्मधारयादेव इष्यते इति अनन्तरं अग्रे अस्ति पञ्चजनात् उपसंख्यानम् पञ्चजनशब्दादपि ख प्रत्ययः भवति इति पञ्चजनशब्दः पञ्चजनात् उपसंख्यानम् इति पञ्चजनात् उपसंख्यानम् इति पञ्चजनीनं पञ्चजनेभ्यः हितं पञ्चजनेभ्यः हितम् इत्यर्थे कारण तत्र सूत्रे पञ्चजन शब्दः न आगतः इति कृत्वा वार्तिककारेण तद्भिन्नं कृतं पञ्चजनात् उपसंख्यानं पञ्चजनेभ्यः तत्र किं भवति पञ्चजनेभ्यः हितम् इत्यर्थे तत्र पञ्चजन शब्दात् ख प्रत्यये पञ्चजनीनम् ईनादेशः सर्वजनात् ठञ् खश्च इति अपरं वार्तिकं सर्वजन शब्दः सर्वजन शब्दात् ठञ् प्रत्ययः अपि भवति ख प्रत्ययः अपि भवति रूपद्वयं भवति सार्वजनिकः सार्वजनिकः कार्यक्रमः शब्दः प्रसिद्धः शब्दः सार्वजनिकः ठञ् प्रत्ययान्तः शब्दः ठञ् प्रत्ययः इकादेशः आदिवृद्धि सार्वजनिकः इति शब्दः सर्वजन शब्दः सर्वजन शब्द सर्वजनेभ्यः हितं सर्वजनेभ्यः हितम् इत्यर्थे सर्वजन शब्दात् ठञ् प्रत्ययः भवति चेत् इक आदेशे आदिवृद्धौ सार्वजनिकः इति रूपं ख प्रत्ययः भवति चेत् सर्वजनीनः इति रूपम् महाजनात् ठञ् महाजन शब्दात् ठञ् प्रत्ययः भवति ख प्रत्ययः न भवति वार्तिकमस्ति एतत् सर्वं बहूनि वार्तिकानि सन्ति अत्र जनपदात् पञ्चजनात् उपसंख्यानं अनन्तरं सर्वजनाठञ् कश्च महाजनाठञ् इति एतत् सर्वं महाजनाठञ् इति
तर्हि महाजनिकः माहाजनिकः इति रूपं भवति माहाजनिकः महाजनशब्दः महाजनशब्दात् ठञ्प्रत्ययः नित्यस्ते आदिवृद्धि ठप्रत्ययस्य इक आदेशः माहाजनिकः इति रूपं भवति महाजनेभ्यः हितम् इत्यर्थे माहाजनिकः एतावत्पर्यन्तं तदुक्त्वा इदानीं भोगोत्तरपदस्य उदाहरणानि भोगोत्तरपदे प्रथमम् उदाहरणमस्ति मातृभोगिनः द्वितीयमस्ति पितृभोगिनः तृतीयमस्ति राजभोगिनः इति मातृभोगिनः इति उदाहरणं माता मातुः भोगः भोगः इति शरीरम् इत्यर्थः अत्र मातुः भोगः शरीरं तस्मै हितः अर्थात् मातृशरीराय हितं हितः इत्यर्थे मातृभोगिनः इति पितृशरीराय हितः इत्यर्थे पितृभोगिनः इति राजभोगे राजभोगः इति अस्ति खलु राजभोगाय हितः राजभोगिनः तत्र नत्वं न भवति इति मातृभोगशब्दः मातृभोगशब्दात् खप्रत्ययः ईनादेशः मातृभोग ईन यस्य यदि चैति अकारलोपः मातृभोग ईन मातृभोगीन एवमेवं पितृभोगेन एवमेव राजभोगेन आचार्यभोगिनः इति कृत्वा तत्र किमस्ति आचार्याद् अणत्वं च इति तत्र अस्ति आचार्याद् अणत्वं च इति आचार्याद् अणत्वं च इति तत्र किं भवति आचार्यभोगी इति तत्र नत्वप्राप्ति भवितुम् अर्हति आचार्यभोगिनः इति नकारस्य स्थाने नत्वं भवितुम् अर्हति परन्तु तत्र एकगणसूत्रमस्ति आचार्याद् अणत्वं च आचार्यशब्दात् तदनन्तरं तत्र नकारस्य नत्वम् आचार्यशब्देभ्यः अनन्तरं तत्र नकारस्य नत्वं तदाश्रित्य नत्वं न भवति तदेव आचार्याद् अणत्वं च इति गणसूत्रं पूर्वम् आगतमस्ति पूर्वम् अस्माभिः एतं गणसूत्रं वयं दृष्टवन्तः तर्हि आचार्यशब्द अन्यथा तत्र निमित्तमस्ति खलु नकारस्य नत्वं भवितुं निमित्तमस्ति परन्तु तत्र किं भवति नियमः कृतः आचार्यशब्दानन्तरं तस्य निमित्तं स्वीकृत्य किं न भवति नकारस्य नत्वं न भवति तेन कारणेन आचार्यभोगिनः इति नकारः भोगिनः इति न भवति भोगिनः इति न भवति इति एतेन सूत्रेण सह वयम् अत्र इदानीं तिष्ठामः।